पुण्यस्य दानम्। दृढव्रतः त्रिविक्रमः पुनरपि वृक्षस्य समीपं गत्वा शवं स्कन्धे आरोप्य यथा पूर्वं श्मशानं प्रति प्रस्थितवान्। तदा शवान्तर्गतः वेतालः अवदत्, राजन्, भवता क्रियमाणः परिश्रमः, लक्ष्यं प्रति भवतः आस्था च आतुलनीयौ। अन्यः कोऽपि एवं करणे न समर्थः, किन्तु केवला एकाग्रता, केवलं पुण्यं च कस्यचित् कार्यस्य साफल्ये साधनं भवितुं न अर्हति। एतदुभयम् अस्ति चेत् कार्यं सेत्स्यति एव इति चिन्तनं मूर्खतायै। भवतः ज्ञानवर्धनाय, मनसः भ्रान्तेः दूरीकरणार्थं च अहं धनगुप्तस्य कथां श्रावयामि। श्रद्धया शृणोतु तावत् इति। अनन्तरं वेतालेन कथारब्धा। अवन्तिराज्यस्य कस्मिंश्चित् नगरे धनगुप्त नामकः कञ्चित् धनवान् पुरुषः वसति स्म। तस्य अपारा सम्पत्तिः आसीत्, किन्तु सः परमकृपणः। अनेकान् वञ्चयित्वा तेषां सम्पत्तिं स्वायत्तीकृतवान् आसीत्। निर्धनानां पीडने तस्य न कोऽपि सङ्कोचः आसीत्। स्वपरभेदं विना बहूनां जीवनं नाशितवान् आसीत् सः। एवं तस्य पापस्यूतः दिने दिने वर्धमानः आसीत्। 50तमे वयसि सः रोगग्रस्तः अभवत्। शय्यातः उत्थाने अपि असमर्थः सः सर्वदा मञ्चे शयनं करोति स्म। तस्य पुत्रः गुणगुप्तः अन्वर्थनामा, स्वभावेन अत्यन्तम् उत्तमः, मृदुभाषी सः, ज्येष्ठानां विषये आदरप्रकटनं स्वकर्तव्यं भावयति स्म। अतः सः कदापि पितुः वचनस्य विरोधं न प्रकटयति स्म। यद्यपि धनगुप्तेन निराकृतं, तथापि गुणगुप्तः कञ्चित् वैद्यम् आनीय पितुः चिकित्सां कारितवान्। धनगुप्तः शीघ्रमेव स्वस्थः जातः, किन्तु तस्य कण्ठः अवरुद्धः अभवत्। सम्भाषणं कर्तुम् असमर्थः सः अभिनयेन एव कार्यं साधयति स्म। तस्य दक्षिणहस्तः अपि कार्यं न करोति स्म। वैद्यैः तदर्थं बहुविधाः चिकित्साः कृताः, किन्तु कोऽपि लाभः न जातः। अन्ते वैद्यैः उक्तम्, पुनश्च धनगुप्तं पूर्ववत् कर्तुं न वयं समर्थाः इति। पितुः अङ्गवैकल्यस्य कारणतः गुणगुप्तः सम्पत्तेः निर्वहणस्य उत्तरदायित्वं यद्यपि स्वीकृतवान्, तथापि पिता पूर्ववद् भवतु, तस्मिन् एव सम्पत्तेः अधिकारः भवतु इत्येव तस्य इच्छा आसीत्। अतः अन्ते सः सन्न्यासिनः शरणं गतः। एकदा महानन्दः नाम कञ्चित् सन्न्यासी गुणगुप्तस्य गृहम् आगतवान्। सः आतिथ्यं स्वीकृत्य गुणगुप्तस्य प्रार्थनानुसारं धनगुप्तं परीक्षितवान्। किञ्चित् कालं नेत्रे निमील्य चिन्तनं कृत्वा सः खेदपूर्णेन स्वरेण गुणगुप्तम् उक्तवान्, धनार्जनार्थं भवतः पित्रा असङ्ख्यानि पापकार्याणि कृतानि सन्ति। तानि सर्वाणि कार्याणि सः दक्षिणहस्तेन करोति स्म इत्यतः तस्य दक्षिणहस्तः निष्क्रियः जातः अस्ति। तस्य मुखेन सर्वदा कटुवचनानि एव निस्सरन्ति स्म इत्यतः तस्य जिह्वा अपि निष्क्रिया। यावत् एषः स्वसम्पत्तेः त्यागं न करोति, तावत् पूर्ववत् न भविष्यति इति। महानन्दस्य वचनं श्रुत्वा धनगुप्तः हृत्पूर्वकं शिरः चालयन् स्वसम्मतिं प्रदर्शितवान्। मरणोत्तरशासनं तेन लिखितम्। स्वस्य समस्तायाः सम्पत्तेः उत्तराधिकारिरूपेण पुत्रः गुणगुप्तः यदा तेन निर्दिष्टः, तदा सः सम्भाषणे समर्थः अभवत्। मरणोत्तरशासनस्य उपरि सः दक्षिणहस्तेन हस्ताङ्कनम् अपि कृतवान्। गृहे सर्वत्र आनन्दस्य छाया प्रसृता।
अस्मिन् सन्दर्भे कश्चन महान् उत्सवः आचरणीयः इति सर्वेषाम् इच्छा अभवत्। सर्वे उत्सवस्य सज्जतायां मग्नाः आसन्। तदा एव आकस्मिकरूपेण गुणगुप्तस्य पुत्रः मणिगुप्तः उच्चैः क्रन्दनं कुर्वन् भूमौ अपतत्। महानन्देन यदा मणिगुप्तस्य परीक्षा कृता, तदा ज्ञातं यत् तस्य दक्षिणहस्तः निष्क्रियः जातः, सम्भाषणसामर्थ्यं च गतम् अस्ति इति। गुणगुप्तः स्वपुत्रस्य दुरवस्थां दृष्ट्वा स्तम्भीभूतः। एतस्य कारणं किम् इति यदा सः महानन्दं पृष्टवान्, तदा महानन्दः, भवतः पितुः पापानि इदानीं भवतः पुत्रस्य जीवनं प्रभावयन्ति सन्ति। भवता या सम्पत्तिः प्राप्ता अस्ति सा पापलिप्ता। पुण्यकार्यार्थम् एतस्य विनियोगेन एव पापस्य नाशः भवितुम् अर्हति। भवतः पिता पुण्यकार्यं कदाचित् न अङ्गीकुर्यात्, किन्तु इदानीम् एषा सम्पत्तिः भवदीया। यदि सः सत्कार्यं निराकरिष्यति, तर्हि पुनश्च रोगग्रस्तः भविष्यति। भवता क्रियमाणानां सत्कार्याणां कारतः पितुः पापकार्याणि यद्दिने पूर्णतः प्रक्षालितानि भवन्ति, तद्दिने एव भवतः पुत्रः पूर्ववत् भविष्यति इति उक्त्वा ततः निर्गतवान्। धनगुप्तः पौत्रस्य स्थितिं दृष्ट्वा अत्यन्तं दुःखितः अभवत्। अहं मम पौत्रस्य दुरवस्थां द्रष्टुं न शक्नोमि। अहं लज्जाम् अनुभवामि, यतः मम पापस्य फलं मम पुत्रैः अनुभवति खलु इति। मम सम्पत्तिं प्रत्यर्पयतु, तेन वा भवन्तः सुखेन स्थातुम् अर्हन्ति इति वेदनापूर्णस्वरेण अवदत् सः। गुणगुप्तः पितुः प्रस्तावं निराकृतवान्। धनगुप्तः पौत्रस्य दुरवस्थां द्रष्टुम् अशक्तः सन् पापनिवारणाय तीर्थयात्रार्थं गतवान्। ततः आरभ्य गुणगुप्तस्य पुण्यकार्याणि आरब्धानि। प्रायः तादृशम् एकमपि कार्यं न अवशिष्टं यत् गुणगुप्तेन न कृतं स्यात्। ग्रामे विद्यमानानां प्राचीनमन्दिराणां पुनर्निर्माणं तेन कारितम्। भक्तानाम् अनुकूल्याय निःशुल्कव्यवस्थाः कल्पिताः। एका पाठशाला आरब्धा, तत्र निःशुल्कं पाठनम् आरब्धम्। अभावपीडितानां साहाय्यं कृतम्। बहुविधदानानि च कृतानि। एकं वर्षम् अतीतम्। तावता महान् व्ययः कृतः आसीत्, किन्तु गुणगुप्तस्य पुत्रस्य आरोग्ये किमपि परिवर्तनं न दृष्टम्। गुणगुप्तस्य पुण्यकार्याणां वार्ता देशे सर्वत्र प्रसृता अभवत्। सर्वे गुणगुप्तं महात्मा इति भावयन्ति स्म। ते बहुधा तस्य प्रशंसाम् आरब्धवन्तः, किन्तु गुणगुप्तः प्रशंसाभिः प्रभावितः न अभवत्। दुःखस्य भारं सोढुम् अशक्तः सः बहु खिन्नः अभवत्। प्रतिदिनं पुत्रस्य समीपं गत्वा तस्य दुरवस्थां दृष्ट्वा अश्रूणि स्रावयन्, मया यत् पुण्यं क्रियमाणम् अस्ति तस्य फलं न प्राप्यते खलु इति चिन्तयन् खेदम् अनुभवति स्म सः। एकदा तस्य बान्धवाः सर्वे एकत्र सम्मिल्य गुणगुप्तं बोधितवन्तः। भवतः पुण्यकार्यद्वारा कः लाभः अभवत्? इदानीं वा भवान् एतादृशकार्येभ्यः दूरे तिष्ठतु। इतरदेशेषु स्ववाणिज्यस्य विस्तरणं करोतु। वयं भवतः साहाय्यं कुर्मः इति। बान्धवानां वचनस्य विशेषप्रभावः तस्मिन् कोऽपि न अभवत्। सः स्पष्टतया, मया कृतैः सत्कार्यैः बहवः निर्धनाः असहायाः लाभान्विताः अभवन्। तेन एव मम तृप्तिः। मम वाणिज्यम् अपि उत्तमरीत्या प्रचलति। वाणिज्यवर्धनस्य विचारः मम सर्वथा नास्ति इति उक्त्वा तान् प्रेषितवान्। तेषु एव दिनेषु तस्य देशस्य राज्ञः पृष्ठे व्रणः उत्पन्नः। बहुविधाः चिकित्साः कारिताः चेत् अपि प्रयोजनं न अभवत्। घोरनिराशया ग्रस्तः राजा मम मरणकालः सन्निहितः इति अचिन्तयत्।
शासनाधिकारं मन्त्रिषु निक्षिप्य सः सत्सङ्गेन कालायापनम् आरब्धवान्। कदाचित् महानन्दः राजानं द्रष्टुम् आगतवान्। राज्ञः दुरवस्थां दृष्ट्वा सः करुणया, राजन्, अहं जानामि यत् भवान् सज्जनः सत्पुरुषः च इति, किन्तु भवता अनवधानेन अन्यायादिकं कृतं स्यात् अपि। कदाचित् भवतः कारणतः निर्दोषिणः दण्डिताः अपि स्युः। दोषिणः च विमोचनं प्राप्य इतोपि अधिकानि पापकार्याणि कुर्वन्तः स्युः। तानि पापानि एव व्याधिरूपेण भवन्तं पीडयन्ति। इदानीं चिकित्सया न किमपि प्रयोजनम्। भवतः राज्यीयः कञ्चित् पुण्यवान् स्वपुण्यं यदि भवते समर्प्यते तर्हि भवान् व्याधिमुक्तः भवेत् इति उक्तवान्। तदा महाराजः अवदत्, भवान् एव वदतु यत् तादृशः पुण्यवान् कः, सः कुत्र अस्ति इति। महानन्दः तं गुणगुप्तस्य नाम सूचितवान्। महाराजः गुणगुप्तम् आहूय स्वस्य इच्छां प्रकटितवान्। तदा गुणगुप्तः, महाराज, मया कृतानि पुण्यकार्याणि परिणामः किञ्चिदपि न दृश्यते। अतः एव मम पुत्रः यथा पूर्वमस्ति। अहं भावयामि यत् मम पुण्यं भवते दत्तं चेत् अपि ततः भवतः कोऽपि लाभः न भवेत् इति उक्तवान्। तदा महानन्दः, गुणगुप्त, भवतः पितुः पापानि खलु भवतः पुत्रेण स्वीकृतानि। तेन भवतः पितुः पापानि प्रक्षालितानि अभवन्। तस्य उत्तराधिकारिणा सता भवता सत्कार्याणि कृतानि। तस्य परिणामतः भवतः सम्पत्तिः त्रिगुणिता अभवत्। सत्कार्यस्य परिणामः न अभवत् इति यत् भवतः चिन्तनम् अस्ति तद् भवतः अविवेकं द्योतयति इति अवदत्। स्वामिन्, सम्पत्तिं प्राप्तुं मया सत्कार्याणि न कृतानि। मम पुत्रः स्वस्थः भवतु इत्येव मम इच्छा आसीत् इति उक्तवान् गुणगुप्तः। तदा महानन्दः अवदत्, भवतः सम्पत्तेः चतुर्थः भागः भवतः पितुः। भागत्रयस्य अधिकारी भवान्। पितुः भागम् आधारीकृत्य भवान् सत्कार्यं कृतवान्। स्वसम्पत्तिम् आधारीकृत्य भवान् सत्कार्याणि करोतु। ततः भवतः पुत्रः स्वस्थः स्यात् इति। महानन्दस्य वचनैः आश्चर्यम् अनुभवन् गुणगुप्तः, यानि पुण्यानि इदानीं मम समीपे सन्ति तानि यदि महाराजाय दद्याम् तर्हि अहम् पुण्यरहितः स्याम्। ततः मम स्थितिः पूर्ववत् एव भवेत्। स्वामिन्, भवान् एव वदतु मया किं करणीयम् इति अवदत्। महानन्दः, भवान् स्वयं निर्णयं करोतु इति अवदत्। गुणगुप्तः क्षणं यावत् विचिन्त्य, मम पुण्येन महाराजस्य यदि स्वास्थ्यलाभः स्यात् तर्हि मम पुण्यानां दानमेव उचितम् इति चिन्तयामि। यतः मम पुत्रः कदा स्वस्थः भवेत् इति तु वक्तुं न शक्यते। अतः अहं पुण्यं महाराजाय दास्यामि इति स्वनिर्णयं श्रावितवान्। महानन्दस्य आध्यक्षे मन्त्रोच्चारणपूर्वकं गुणगुप्तः स्वपुण्यं राज्ञे सहर्षं समर्पितवान्। राज्ञः व्याधिः अनुक्षणम् अपगतः। सन्तुष्टः राजा गुणगुप्ताय प्रभूतं धनं दातुम् इष्टवान्। तदा गुणगुप्तः महाराजं प्रति, भवान् मह्यं यद् धनं दातुम् इच्छति तेन प्रजाहितकार्यं करोतु, निस्वार्थसेवायां मनः योजयतु इति उक्त्वा राज्ञः अनुमतिं स्वीकृत्य ततः निर्गतवान्। महानन्दः अपि गुणगुप्तेन सह गतवान्। तावता धनगुप्तः तीर्थयात्रां समाप्य प्रत्यागतवान्। सर्वेषाम् उपस्थितौ एव काचित् विचित्रघटना प्रवृत्ता। धनगुप्तेन आनीतं गङ्गाजलं पीत्वा मणिगुप्तः पूर्ववत् स्वास्थ्यं प्राप्तवान्। एतां कथां श्रावयित्वा वेतालः त्रिविक्रमम् अवदत्, राजन्, गुणगुप्तेन बहुविधपुण्यकार्याणि कृतानि। राज्यस्य सर्वे जनाः तं प्रशंसन्ति स्म। तादृशस्य पुण्यवतः पुण्यानि अपि
तत्पुत्रस्य स्वास्थ्यलाभाय न अभवन्। किन्तु धनगुप्तसदृशः पापी तीर्थयात्रां कृत्वा गतवान् इत्येतेन केवलं कथं मणिगुप्तः स्वस्थः अभवत्? कथम् एवं प्रवृत्तम्? मम समस्यायाः समाधानं जानन् अपि यदि भवान् न वदेत्, तर्हि भवतः शिरः सहस्रधा भग्नं भवेत् इति। तदा त्रिविक्रमः अवदत्, यस्मिन् क्षणे धनगुप्तः स्वसम्पत्तिं पुत्राय समर्प्य पौत्रस्य स्वास्थ्यं मनसि निधाय तीर्थयात्रार्थं गतवान्, तस्मिन् एव क्षणे सः पापमुक्तः अभवत्। किन्तु मणिगुप्तः स्वस्थः अभवत् इत्यत्र धनगुप्तेन आनीतं गङ्गाजलं कारणं न, अपि तु गुणगुप्तस्य पुण्यमेव कारणम्। तावत्पर्यन्तं गुणगुप्तस्य पुण्ये स्वार्थः आसीत्। किन्तु यदा सः निस्वार्थभावेन स्वपुण्यं राज्ञे समर्पितवान्, तदा एव तस्य पुत्रः पूर्ववत् जातः। स्वार्थहीनदाने महती शक्तिः भवति। दानेषु पुण्यदानम् अत्यन्तं श्रेष्ठम् इति। एवम् उपायेन राज्ञः मौनभञ्जनं कर्तुं शक्तः वेतालः शवेन सह अदृश्यः भूत्वा पुनश्च वृक्षे लम्बमानः अतिष्ठत्।